हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 37तमं दिनम्। अस्यां गुरुपूर्णिमायां गुरुवासिषे वयं प्रार्थयामहे। इदानीं वयं लघुपरीक्षायाः उत्तराणि वयं पश्यामः। ये न स्वीकृतवन्तः परन्तु स्वीकर्तुम् इच्छन्ति अग्रे कृपया इतः निर्गन्तुं शक्नुवन्ति। प्रायशः मुद्रणं दृष्ट्वा परिशीलनं कर्तुं शक्नुवन्ति। परन्तु ये लिखितवन्तः अथवा ये ज्ञातुम् इच्छन्ति उत्तराणि ते अत्र स्थातुं शक्नुवन्ति। So those who already attempted and like to know the answers, they can stay, and those who like to do it offline after some time when you are free, then in that case you attempt the exam, then you can look up these answers after the recordings are out. अस्तु वयं क्रमेण पश्यामः। अस्तु तत्र प्रथमं प्रश्नं पश्यामः। एकारस्य अचिपरे अयादेशः एव इति कथम् इत्युक्ते केन सूत्रेण निर्णीयते। अत्र एकारस्य एचो यवायावः इत्यत्र एच् वर्णस्य चत्वारः आदेशाः। तत्र एकारस्य ऐ अत्येव आदेशः भवति इति कथं ज्ञायते। तत्र उत्तरं यथासङ्ख्यम् अनुदेशः समानाम् एतत् सूत्रं तत्र उत्तरम्। अत्र क्रमशः एकारस्य ऐ आदेशः एवं क्रमशः तत्र भवति। प्रथमस्य प्रथमः, द्वितीयस्य द्वितीयः इत्येव। तत्र द्वितीयः प्रश्नः, यान्तावान्तादेषु यवयोर्लोपः कथं वैकल्पिकम्। अत्र यान्तावान्तादेशेषु तत्र ऐ औ इत्यत्र यकारस्य वकारस्य च विकल्पेन लोपः भवति। केन सूत्रेण? लोपः शाकल्यस्य तेनेन। तत्र शाकल्यस्य इत्येतत् अस्ति इति कारणेन तत्र वैकल्पिककार्यं भवति। अत्र शाकल्यः इति वैयाकरणस्य नाम। पुनः पूर्वत्र सिद्धं सूत्राधिकारस्य अपरं नाम किम्? ततः परं यानि सूत्राणि सन्ति तत्सर्वं त्रिपादी सूत्राणि अथवा त्रिपादी इति तत्र तस्य भागस्य नाम। पुनः अच्सन्धिकार्याणि सपादसप्ताध्याय्यां नास्ति आम् उत न। अत्र न सर्वाणि अच्सन्धिकार्याणि अच्सन्धिसूत्राणि सपादसप्ताध्याय्याम् एव सन्ति। अत्र षष्ठाध्यायस्य प्रथमपादे कानिचन अपरत्रापि भवन्ति। पञ्चमः प्रश्नः, कानि अच्सन्धिकार्याणि यवयोर्लोपात् परं भवितुम् अर्हन्ति। अत्र एकं स्मर्तव्यम्। अत्र यदि यवयोर्लोपः लोपशाकल्यस्य तेनेन भवति तत्सूत्रं त्रिपाद्यां विद्यते। अतः ततः परं कान्यपि अच्सन्धिकार्याणि नैव सम्भवन्ति, यतः तानि सर्वाणि अपि सपादसप्ताध्याय्यां सन्ति। अतः त्रिपादी सपादसप्ताध्यायीं प्रति असिद्धा इति कारणेन कान्यपि भवितुं नार्हन्ति इति उत्तरम्। पुनः गव्यप्रक्रियां लिखत। प्रायशः भवन्तः स्वयं लेखितुं शक्नुवन्ति इति मन्ये। अनन्तरं गोयुतिः तथा गव्युतिः इत्यनयोः अर्थः कः लोके। अत्र लोके रूपद्वयमपि दृश्यते, गोयुतिः तथा गव्युतिः। अत्र गोयुतिः यत्र अध्वपरिमाण अर्थः न भवति तत्र अवादेशः न भवति, तेन गोयुतिः इति भवति। इति गवां समूहः इत्येव। गव्युतिः नाम तत् यत्र अध्वपरिमाण अर्थः भवति तत्र गव्युतिः इति प्रयोगः लोके। तादृशं तत्र लेखनीयम्। अत्र अध्वपरिमाणे च इति वार्तिकम् अस्माभिः पठितम्। पुनः वान्तो इ प्रत्यये इत्यत्र एकः पूर्वपरयोः इत्ययम् अधिकारो वर्तते। अत्र वान्तो इ प्रत्यये इत्येतत् सूत्रम् एकः पूर्वपरयोः इत्यत्र वर्तते वा न। अत्र एकः पूर्वपरयोः तस्मात् परमेव भवति इति कारणेन न इति उत्तरम्। पुनः नवमः प्रश्नः, आद्गुणः इत्यत्र तपरकरणं तपरस्तत्कालस्य इत्यनेन भवति वा आम् उत न। न भवति। आद्गुणः तत्र तपरकरणमेव नास्ति। तत्र विद्यमानः तकारः पञ्चम्यन्त तकारः। अतः अकारात् इत्यर्थे तत्र अकारस्य पञ्चम्यन्तं रूपम्, अतः आद् इति भवति। अतः तत्र तपरकरणं न कृतम्। अतः अनेन सूत्रेण तत्र तकारः न आगतः।
अतः न इति उत्तरम्। दशमः प्रश्नः तपर इत्यत्र कः समासः विग्रहः कः? अत्र समासद्वयमपि भवितुमर्हति, तत्पुरुषः तथा बहुव्रीः। तात्परः इति तत्पुरुषसमासः, रः परः यस्मात् सः इति बहुव्रीः समासः। पुनः गुणवृद्धि विधायके सूत्रे के वृद्धिरादैच् पुनः अदेङ्गुणः सूत्रद्वयम्। द्वादशः प्रश्नः उरण्रपरः इत्यत्र अणा सवर्णाः अपि गृह्यन्ते वा न वा? गृह्यन्ते। उरण्रपरः तत्र सवर्णाः अपि गृह्यन्ते, अतः एव वृद्धिरेचि इत्यत्र विधाने तत्र आरादेशः भवति। यदि अत्र सवर्णाः न गृह्यन्ते तत्र आरादेशः नैव भवति। अत्र एतावत्पर्यन्तं प्रश्नाः सन्ति वा? एनी क्वश्चन्स् सो फार् टिल् 12 क्वश्चन्स्? महोदय, नवमप्रश्नस्य उत्तरं न अवगतं महोदय। अहम् आम् इति लिखितवती, तद् किञ्चित् विवृणोति वा महोदय? तदेव आद्गुणः तत्र तपरकरणमेव नास्ति। यदि तपरकरणं भवति तर्हि केवल आकारस्य एव गुणविधानं भवति। सीता किम् उदाहरणं किं वदति वा? सीता उत्तिष्ठति, तत्र गुणसन्धिः नैव, तत्रैव गुणसन्धिः भवति यदि तपरकरणं कृतं चेत्। परन्तु अन्यत्र यत् ह्रस्वकारः भवति तत्र गुणसन्धिः नैव भवति, अतः तत्र तपरकरणं न कृतम् इत्येव शास्त्रं। प्रायशः एकवारं तत्र पूर्वमेकवारं गत्वा पश्यतु, तत्र विचारः कृतः। आद्गुणः इत्यत्र तपरकरणं कृतं वा न वा इति प्रश्नः। अतः ऋत्यकः तत्र ऋत् इति तत्र तपरकरणं कृतं, तादृशम् अत्र तपरकरणं कृतं वा न वा इति प्रश्नः। अस्तु महोदय, धन्यवादः। अस्तु, नमस्ते महोदय, हर्ष अस्मि। प्रश्न 6th क्वेश्चन, गव्य प्रक्रियां लिखत, तत्र गच्छति one is there, then another one which comes with the upasarga, agachati, pratigachati. Those things we are supposed to write, or we are supposed to write differently? This is gavya, not related to gam dhatu. It's go related one. Oh, I made a mistake completely then. Oh, okay. Yeah, you just see the last 5 lessons, 5 days course where we have gavya prakriya. Gavya, Navya are the examples for some sutrams. Can you just give me one example and I will recall? No, this Gavya itself is a word derived using one of the sutrams of this syllabus. So Gavya and Navya are the examples. Can somebody recollect what is that sutram? The name can you post in the chat? Another question is written, question number 10. Where the samasa is tatpurush and bahuvrihi. That I managed to write, but then you are putting 3 stars. That means, are you expecting something for detailed explanation or any other No, examples to add into it? Prashnam pashyatu. Kaha samasah? Tatpurusha bahuvrihi. Vigraha kaha? That's why I put stars. So you have to write vigraha for both. So what is the vigraha in the tatpurusha paksha and what is the vigraha in the bahuvrihi paksha? Yeah, that's right. Actually, Vantoyi Pratyaya is the right one. Yeah, astu. महोदय, मम संशय प्रश्ने मम अपि अस्ति। गव्य इति गो, अत्र यचोयवयवः इति सन्दर्भे एतद् प्रश्नः अस्ति किल। गो इयं गव्यम् इति भवान् पूर्वं अत्र उदाहरणे दत्तवान्। इ गो इय भवति वा अत्र? गो प्लस् यत् भवति, तत्र पुनः गो ओकारस्य अवादेशः अवान्तो इ प्रत्यये इत्यनेन भवति. So you have to write complete prakriya, the complete sequence you have to write and derive the word gavya. अस्तु धन्यवादः. Yeah, अस्तु. गो प्लस् यत्. हरि ओम् महोदय. हरि ओम्.
महोदय अच संधि कार्याणि सप्ताध्यायं नास्ति उक्तं महोदय आम न न इति उत्तरम् अस्य प्रश्नस्य न इति उत्तरं तर्हि कः अर्थः सपादसप्ताद्याम् अच्सन्धिकार्याणि सन्ति इति अर्थः सर्वम् अच्सन्धि कार्याणि तु महोदय सपादसप्ताहे मध्ये महोदय सपादसप्ताद्याम् सन्ति इति अर्थः तत्र अच्सन्धिकार्याणि तत्र सन्ति ओ मया तत्र नास्ति इति लिखन् तत्र दोषः वर्तते नासन्ति इति लेखनीयम् अस्तु अस्तु Alright, we'll go to the next set of questions. त्रयोदशः प्रश्नः उपसर्गाः सर्वदा निपाताः एव आम् उत न आम् इति उत्तरम् उपसर्गाः सर्वदा यद्यपि उपसर्गसंज्ञा भवति तथापि तत्र निपातसंज्ञा अवश्यं तेषां भवत्येव पुनः प्राचार्यः इत्यत्र प्राशब्दः उपसर्गः वा नैव तथा वक्तुं न शक्नुमः तत्र सन्दर्भं दृष्ट्वा तत्र प्रादिसमासः वर्तते चेत् तत्र उपसर्गसंज्ञा न भवति यदि प्रादिसंज्ञा न भवति तर्हि तत्र उपसर्गसंज्ञा भवति अतः तत् वाक्यं दृष्ट्वा एव वक्तुं शक्नुमः अत्र अस्य विचारः पूर्वस्यां कक्षायाम् अस्माभिः कृतः इति कारणेन अत्र न उच्यते पुनः प्रादयः इत्यनेन का संज्ञा विधीयते अत्र निपातसंज्ञा विधीयते पुनः षोडशः प्रश्नः यान्तावान्तादेशस्य यान्तवान्तादेशस्य सर्वाण्यपि उदाहरणानि लघुसिद्धान्तकौमुदितः लिखन्तु so you just have to refer the लघुसिद्धान्तकौमुदी text and write because the examples given in the our Moola Grantha are the standard examples in whatever case it is we should not forget those examples given in the Moola text and that we should remember that's the expectation and this is actually part of 16th question so it is not a mandatory question but it's good to know the exact examples of Laghu Siddhanta Kaumudi so that's where I have given it here and सप्तदशः प्रश्नः चत्वारि वाक्यानि लिखत यत्र असमासस्थले पदयोः मध्ये गुणसन्धिः अस्ति इत्युक्ते you just have to frame 4 sentences where you get gunasandhi between the words which has these cases like a plus e, a plus e, a plus u, a plus r. Not just a word examples. It's not just like suryodaya or something or deveshaha tata. I'm not expecting that way, but we should have proper 4 sentences and this particular gunakaryam happens between padams and there is no samasa in between them. So such examples you have to write. Maybe you can post the answers in the group if you have written them so we can see if they are right or not. And next one is Panina Mangalacharanam Kritam va Nava Kritam chet Katham Nyayate Atra Udaharanam Atra Pramanam Vriddhiradesh Tata Bhuvadeyo Datava. So in these Sutra Prasangas we have discussed that Panini has done the Mangalacharanam because in the Vriddhiradesh Vriddhi Shabda comes in the beginning that's the first Sutra in the Ashtadhyayi so he has done the Mangalacharanam and मङ्गलमध्यानि इत्यनेन तत्र मध्ये अपि मङ्गलाचरणं कृतं पाणिना अत्र भुवादयः धातवः इत्यत्र वा इति प्रयोगः मङ्गलार्थकः प्रयोगः तद् प्रायशः अस्मिन् पाठ्यक्रमे नास्ति परन्तु यदि तदपि लिखितं समीचीनं but this is actually not part of the exam syllabus the भुवादयो धातवः comes later अस्तु अग्रे प्लुत ऐच् वर्णस्य वृद्धिसंज्ञा भवति वा न वा प्लुतवर्णानां वृद्धिसंज्ञा न भवति किमर्थम् चेत् तत्र तपरस्तत्कालस्य इत्यनेन तत्र तपरकरणं कृतं वर्तते इति कारणेन तत्र प्लुतस्य वृद्धिसंज्ञा न भवति दीर्घवर्णानामेव वृद्धिसंज्ञा भवति अनन्तरम् उपसर्गात् ऋति धातोः इत्यत्र उपसर्गशब्दस्य अभावे का आपत्तिः So in this case, if upasarga word is not there in the sutra, what would be the problem? That means in which word cannot be derived correctly. The example is karchati is the example. If you want to elaborate it, the vigraha will be or padachara will be ka richati. So in that case, ka richati there, ka is not a upasarga. So if upasarga padam is not there, then the ka richati there also we would have got the vriddhi sandhi.
then it would have become karchati is the form. But actually there the guna sandhi happens. So it will be aradesha, so it will be karchati is the form, but we actually get karchati. So we cannot derive karchati form if we do not have the upasarga word in the sutra. So this example for that, or you can give any example where any non-upasarga word in the beginning which is ending with akara or akara plus the rikara adi dhatu rupa. You can give any such example, that is fine here. So this completes the question paper. Any questions here? महोदय एतद् प्रादेयः इत्यनेन का संज्ञा विधीयते? अत्र प्रथमं निपातसंज्ञा, अनन्तरं क्रियायोगे विसर्गसंज्ञा अपि भवति किल? सूत्रक्रमः कः? प्रादेयः तस्मात् परमेव उपसर्गाः क्रियायोगे. आम्, तथा उपसर्गसंज्ञा इतः परमेव भवति. आम्, द्वयोः आवश्यकं वा लेखितुं? न एकं प्रादेयः एतत् सूत्रमत्र, एतद् प्रादेयः इति प्रापरा इत्यादि न, प्रादेयः इति सूत्रं, तेन सूत्रेण का संज्ञा भवति, अत्र निपातसंज्ञा भवति. अस्तु, धन्यवादः. वयम् अग्रिमकक्षायां मिलिष्यामः.